सृष्टि स्थिति प्रलय साधन शक्ति रेखा छाये वयस्य भुवनानि विवर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्यते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यदा दधि विकारविशेषयोगात् सञ्जायते न हि तथा पृथगस्ति हेतोः यश्चम्पुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाच्चदेव हि दशान्तरमप्युपेत्य दीपायते विवृतहेतुसमानधर्मा यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवजले भजति स्म योगा निद्रामनन्तजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य बलां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिष्पसितकालमथावलम्ब्य जीवन्ति व्योमविरजा जगदण्डनाथा विदेशगणादिराजा विघ्नादिहन्तृमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महीककनमप्पुमरुद्दिशश्च कालस्तदात्ममनसेति जगत्त्रयाणि यस्मात् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरे सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजा यस्याज्ञया भ्रमति